अघोरकवचम् अघोरमूर्तिकवचम्। ॐ श्रीगणेशाय नमः। अथ घोरकवचं लिख्यते। श्री अघोरभैरवाय नमः। भैरवी उवाच भगवन् करुणाम्भोधे शास्त्राम्भोनिधिपारगः। पुरास्माकं वरो दत्तः तं दातुं मे क्षमो भव। भैरव उवाच सत्यं पुरा वरो दत्तो वरं वरय पार्वती। यत्किञ्चिन्मनसिष्टं स्यात् तद्दातुं ते क्षमोऽस्म्यहम्। देवी उवाच घोरस्य महादेव कवचं देवदुर्लभम्। शीघ्रं मे दयया ब्रूहि यद्यहं प्रेयसी तव। भैरव उवाच घोरकवचं वक्ष्ये महामन्त्रमयं परम्। रहस्यं परमं तत्त्वं न चाख्येयं दुरात्मने। अस्य श्री अघोरकवचस्य महाकाल भैरव ऋषिः। अनुष्टुप् छन्दः श्रीकालाग्निरुद्रो देवता। किष्मीं बीजं किष्मा शक्ति किष्मकीलकं। श्री अघोरविद्या सिद्ध्यर्थं कवचपाठे विनियोगः। अथ मन्तः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः। ॐ अघोरो मे शिव पातु श्री मे घोरो ललाटकम्। ह्रीङ्घोरो मे अवतान्नेत्रे ह्रीङ्घोरो मे अवताच्यति। सोत्तरेभ्योऽवताङ्गडोक्षीणासं पातु सर्वतः शम्। मुखं पातु मे शर्वो घोरः सर्वोऽवताङ्गलम्। घोरश्च मे वतात् स्कन्धो हस्तो ज्वलन्नमोऽवतु। ज्वलनं पातु मे वक्षः कुक्षिं प्रज्वलरुद्रक। पार्श्वो प्रज्वलरूपेभ्यो नाभिं मे घोररूपवृत्। शिश्नं मे शूलपाणिश्च गुह्यं रुद्रः सदातु। कटिं मे मृतमूर्तिश्च मेढ्रेयानीलकण्ठकः। उरुचन्द्रजट पातु मे त्रिपुरान्तकः। जङ्घे त्रिलोचनः पातु गुल्फौ याज्ञरूपवान्। अघोरो अङ्घ्रि च मे पातु पादौ मे अघोरभैरः। पादादिमूर्धपर्यन्तमघोरात्मा शिवोऽमतु। शिरसः पादपर्यन्तं पायान्मे घोरभैरः। प्रभाते भैरः पातु मध्याहे वटुकोऽमतु। सन्ध्यायां च महाकालो निशायां कालभैरः। अर्धरात्रे स्वयं घोरो निशान्ते मृतरूपधृत्। पूर्वे मां पातु ऋग्वेदो यजुर्वेदस्तु दक्षिणे। पश्चिमे सामवेदो यादुत्तरे धर्मवेदकः। आग्नेयामग्निर्द्यान्मानैरुत्या नित्यचेतना। वायमां रौद्ररूपो यादैशान्यां कालशासनः। ऊर्ध्वोऽर्ध्वरेताश्च पाताले परमेश्वरः। दश दिक्षु सदा पायाद्ते
मुखः पातु पथि मां शङ्करो मतु निषण्णं योगध्येयो याद्गच्छन्तं वायुरूपभृत् गृहे शर्वः सदा पातु बहिः पायातृषध्वजः सर्वत्र सर्वदा पातु मामघोरोऽथ घोरकः रणे राजकुले दुर्गे दुर्भिक्षे शत्रुसंसदि द्यूते मारिभये राष्ट्रे प्रलये वादिनाकुले अघोरेभ्योऽथ घोरेभ्यो वतान्मां घोरभैरवः घोरघोरतरेभ्यो मा पायान्मन्मथसङ्गरे सर्वतः सर्वेभ्यो भोजनामसरेवद्यो नमस्ते मरोपेभ्यो वको मां घोरभैरवः सर्वत्र सर्वनागालं सर्वङ्गं सर्वभीतिषु हम्येन्नं लोकं शं शं सं हं लं शाङ्गघोरकः अघोरस्ताय फट्टातु अघोरो मनं स भैरवः अस्वैगुञ्चयस्पानं स्फलन्यण्णामवरुचिकन् पट् सर्वं मामघोरोऽप्यान् मामठाघोरः स भैरवः आयागङ्गासमन्वैदन्तन्यौ यदुमस्तु मामकम् पट् सर्वं पातु मे मृत्युं अघोरो माख्यघोरकः सारे समे च पीपाखे घोरेभ्यः च अघोरकः घोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः ॐ श्रीं ह्रीं क्लीं सौः कश्मं पातु नित्यं मां श्री अघोरक इतीदं कवचं गुह्यं त्रिषु लोकेषु दुर्लभम् मूलमन्त्रमयं दिव्यं त्रैलोक्ये सारमुत्तमम् अदातव्यमवाच्यं च कवचं गुह्यमीश्वरे अप्रष्टव्यमस्तोतव्यं दीक्षाहीनेन मन्त्रिणा अदीक्षिताय शिष्याय पुत्राय शरजन्मने अदीक्षिताय शिष्याय पुत्राय शरजन्मने न दातव्यं न श्रोतव्यम् इत्याद्या मामकां शृणु परं श्रीमहिमानं च शृणु चास्य सुवर्मणः अदीक्षितो यदा मन्त्री विद्यागृह्णुः पठेदिदं सदीक्षित इति जज्ञेयो मान्त्रिकः साधकोत्तमः यः पठेन्मनसा तस्य रात्रौ ब्राह्मे मुहूर्तके पूजाकाले निषेधे च तस्य हस्ते अष्टसिद्धयः दुःस्वप्ने बन्धने धीरे कान्तारे सागरे भये पठेत् कवचराजेन्द्रं मन्त्री विद्यानिधिं प्रिये सर्वं तत्प्रशमं याति भयं कवचपाठनात् रजः सत्त्वतमो रूपमघोरकवचं पठेत् वाञ्छितं मनसा यद्यत्तत् प्राप्नोति साधकः कुङ्कुमेन लिखित्वा च भूर्जत्वचिरवो शिवे केवलेन सुभक्ष्ये च धरेन्मूर्धनि वा भुजे यद्यदिष्टं भवेत् तत्तत् साधको लभते अचिरात् यद्गृहे अघोरकवचं वर्तते तस्य मन्दिरे विद्या कीर्तिर्धनारोग्यलक्ष्मी वृद्धिर्न संशया जपेच्छाघोरविद्यां यो विनानि नैव वर्मणा
जपन् स्तोत्रं तथा मनुं सत्यसिद्धिं समायाति अघोरस्य प्रसादतः। इति श्रीदेवदेवेशि अघोरकवचं स्मरेत्। गोप्यं कवचराजेन्द्रं गोपनीयं स्वयो